इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। ईरानदेशः स्वस्य परमाणुसौकर्येषु अमेरिकीयसैन्याक्रमणस्य निन्दां कुर्वन् उक्तवान् यत् अन्ताराष्ट्रियविध्याः संयुक्तराष्ट्रसङ्घशासनपत्रस्य च गभीरोल्लङ्घनमस्तीति। अन्ताराष्ट्रिय परमाणु ऊर्जा संस्था ईरानदेशस्य आपत्कालीनस्थितिं दृष्ट्वा श्वः आपत्कालीनसभाम् आयोजयिष्यति। तेनोक्तं च यत् साम्प्रतं यावत् ईरानस्य परमाणुस्थलेषु कृताक्रमणैः विकिरणस्तरेषु वृद्धिः नाभवदिति। प्रधानमन्त्री नरेन्द्र मोदी अद्य ईरानदेशस्य राष्ट्रपतिना सह वार्तालापं कृत्वा ईरान इस्राएल देशयोः मध्ये वर्तमानस्य द्वन्द्वस्य वृद्धौ गभीरां चिन्तां प्रकटितवान्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य फोरेन्सिक् विश्वविद्यालयस्य CFSL इत्यस्य च शिलान्यासार्थं द्विदिवसीययात्रायां रायपुरे अस्ति। श्रीलङ्कादेशः नेपालदेशश्च ऑपरेशन सिन्धु इत्यस्य अन्तर्गतम् ईरानदेशात् स्वनागरिकाणां निष्कासने साहाय्यार्थं भारतसर्वकाराय धन्यवादं प्रायच्छताम्। अपि च एण्डर्सन् तेन्दुल्कर ट्रॉफी क्रीडायाः प्रथमायां स्पर्धायाम् आतिथेयः इंग्लैण्डदेशः तृतीयदिने प्रथमपार्याः क्रीडायां भारतं विरुध्य 5 क्रीडकानां हानौ 90-200 धावनाङ्कान् रचितवान्। अथ वार्ताः विस्तरेण। ईरानदेशः बेन गुरियोन विमानस्थानकं जैविक संशोधनकेन्द्राणि कमाण्ड कोरिट्रोल सौकर्याणि च लक्ष्यीकृत्य ऑपरेशन ट्रू प्रॉमिस 3 इत्यस्य भागरूपेण अस्य वर्षस्य प्रारम्भे एव इस्राएलदेशं विरुध्य स्वस्य सर्वाधिकं महत्वपूर्णं प्रक्षेपास्त्रप्रहारं निष्पादयत्। इस्लामिक रिवोल्यूशनरी गार्ड कॉर्प्स इत्यनेन दृढीकृतं यत् सद्यः एव अमेरिका इस्राएल देशयोः ईरानी भूभागे कृतानां वायु आक्रमणानां प्रतिक्रियारूपेण आक्रमणानि प्रारब्धानीति। येन वर्तमानस्य पश्चिम एशियायाः द्वन्द्वे आपत्करवृद्धिः अभवदिति। अन्ताराष्ट्रिय परमाणु ऊर्जा संस्था इत्यस्य प्रमुखेन राफेल ग्रोसी इत्यनेन प्रोक्तं यत् ईरानदेशस्य तात्कालिकस्थितिं दृष्ट्वा अन्ताराष्ट्रिय परमाणु ऊर्जा संस्था श्वः आपत्कालीनं सम्मेलनम् आयोजयिष्यति। अद्य सामाजिकप्रसारमाध्यमे ग्रोसी इत्येषः अवदत् यत् ईरानदेशस्य परमाणुसौकर्येषु अमेरिकादेशस्य सैन्य आक्रमणानन्तरं सः एजेन्सी इत्यस्य बोर्ड ऑफ गवर्नर्स इत्यस्य च आपत्कालीनसभाम् आहूयतेति। प्रधानमन्त्रिणा नरेन्द्र मोदिना अद्य ईरानदेशस्य राष्ट्रपतिना मसूद पेजेश्कियान इत्यनेन सह वार्तालापं कृत्वा ईरान इस्राएल देशयोर्मध्ये सद्यः एव उद्भूतस्य उद्विग्नतायाः विषये गभीरा चिन्ता प्रकटिता। सामाजिकप्रसारमाध्यमे चर्चायां नेतारौ वर्तमानस्थितिं विस्तरेण चर्चितवन्तौ। श्रीमोदी सामाजिकप्रसारमाध्यमिकसन्देशे अकथयत् यत् क्षेत्रीय शान्तेः सुरक्षायाः स्थिरतायाः च शीघ्रतया स्थापनस्य मार्गः युद्धविराम एवास्तीति। नेपाल श्रीलङ्कादेशाभ्यां भारताय आभारभावभरितभावाः सन्ति प्रेषिताः। ध्यातव्यमस्ति यत् ईरानदेशात् ऑपरेशन सिन्धु इत्यभियानमाध्यमेन भारतीयनागरिकैः सह श्रीलङ्का नेपालयोरपि नागरिकाः भारतीयदलेन सकुशलं प्रत्यानीताः आसन्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in इत्यत्र वेबसाइट इत्यत्र अथ न्यूज़ ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। गृहमन्त्री अमित शाहः छत्तीसगढ़स्य द्विदिवसीययात्रायां रायपुरं सम्प्राप्तोऽस्ति। यात्रावधौ सः राज्यस्य राजधान्यां रायपुरनगरे नारायणपुरमण्डले च विभिन्नेषु कार्यक्रमेषु भागं गृहीतवान्।
केन्द्रीय गृहमन्त्री अमित शाहः अद्य रायपुरनगरे राष्ट्रिय न्यायवैद्यकीय विज्ञान विश्वविद्यालयस्य केन्द्रीय न्यायवैद्यकीय विज्ञान प्रयोगशालायाश्च परिसरस्य शिलान्यासम् अकरोत्। अयं फोरेन्सिक विज्ञान विश्वविद्यालयः प्रायः 400 कोटिरूप्यकाणां व्ययेन 24 एकड़ इति क्षेत्रे निर्मितः भविष्यति। अत्रावसरे केन्द्रीय गृहमन्त्री अमित शाहः अवदत् यत् प्रसंस्कृतसमाजे हिंसायाः रक्त आतङ्कयोश्च स्थानं नास्तीति। सः अवदत् यत् सर्वकारः नक्सलमतस्य उन्मूलनं कर्तुं सङ्कल्पं कृतवान् अस्ति, शीघ्रमेव तत् पूरयिष्यति च। मैंने छत्तीसगढ़ में ही कहा था कि 31/3/2026 ये देश नक्सलवाद से मुक्त हो जाए। और मित्रों, मैं फिर से बात विश्वास के साथ दोहराना चाहता हूं, जिस तरह से सुरक्षा बलों ने पराक्रम किया है, हमारी सूचना एजेंसियों ने सटीक रणनीति बनाई है, हमें लक्ष्य को सिद्ध कर कर रहेंगे। मैं छत्तीसगढ़ वासियों को कहकर जाता हूं कि हर बार बारिश में नक्सली थोड़ा आराम कर लेते थे, इस बार बारिश में भी हम उनको सोने नहीं देंगे। श्री शाहः अद्य नया रायपुरनगरे सुरक्षाविषयिकविषयेषु छत्तीसगढ़स्य तथा समीपस्थानां राज्यानां पुलिस महानिदेशकैः अतिरिक्त पुलिस महानिदेशकैश्च सह मेलनं करोति। अन्यस्मिन् सभायां केन्द्रीयः गृहमन्त्री वामपथोग्रवादात् सुरक्षायाः समीक्षामपि अकरोत्। श्वः केन्द्रीय गृहमन्त्री वस्त्र विभागस्य नारायणपुरमण्डलस्य अबुझमध क्षेत्रं गत्वा तत्र ग्रामवासिभिः सह संवादं करिष्यति। एतदतिरिच्य केन्द्रीय गृहमन्त्री नारायणपुरमण्डलस्य ईर्कभट्टी क्षेत्रे स्थितस्य सीमा सुरक्षाबलस्य शिबिरमपि गत्वा भटैः सह संवादं करिष्यति। पहलगाम आक्रमणविषये राष्ट्रिय न्यायाभिकरणेन NIA इत्यनेन महत्वपूर्ण सफलता अधिगता। आततायिनां शरणदातृषु 2 अभिकरणेन निगडितौ। ईरानदेशः स्वस्य परमाणुसौकर्येषु अमेरिकादेशस्य सैन्य आक्रमणस्य दृढतया निन्दाम् अकरोत्। तेन उक्तं च यत् इदम् अन्ताराष्ट्रियविध्याः संयुक्तराष्ट्रसङ्घस्य शासनपत्रस्य च गभीरोल्लङ्घनम् अस्तीति। ईरानदेशस्य विदेशमन्त्रालयः एतत् आक्रमणं क्रूरतायाः कृत्यम् इति अमन्यत्। तेन सञ्चेत्तं च यत् परिणामानां कृते संयुक्तराज्यं देशः एव पूर्णतया उत्तरदायी भविष्यतीति। अमेरिकीयसैनिकाः इस्रायेलदेशेन सह समन्वयं कृत्वा ईरानदेशस्य परमाणु सांस्थानिकस्थलेषु यथार्थसैन्यप्रहारं कृतवन्तः इति कारणात् ईरानदेशस्य विदेशमन्त्री सैयद अब्बास अराघची इत्येषः संयुक्तराज्यामेरिकादेशस्य निन्दाम् अकरोत्। एतत्पूर्वम् अद्य प्रातः राष्ट्राय कृतसम्बोधने श्री ट्रम्पः ईरानदेशस्य परमाणुस्थलानामुपरि कृताक्रमणानि अद्भुतरूपेण सफलानि इति वर्णितवान्। उक्तवान् च यत् आक्रमणानाम् उद्देश्यम् ईरानदेशस्य परमाणुसंवर्धनक्षमतायाः निवारणं, विश्वस्य प्रथम आतङ्कप्रायोजकराष्ट्रस्य परमाणु आपदायाः निवारणं च आसीदिति सः उक्तवान्। Fordo, Natanz, and Esfahan for years as they built this horribly destructive enterprise. Our objective was the destruction of Iran's nuclear enrichment capacity. I can report to the world that the strikes were a spectacular military success. Iran's key nuclear enrichment facilities have been completely and totally obliterated. Iran, the bully of the Middle East, must now make peace. If they do not, future attacks will be far greater. इस्रायेल देशस्य प्रधानमन्त्री बेंजामिन नेतन्याहुः ईरान देशस्य परमाणु स्थापनानामुपरि कृताक्रमणस्य निर्णयाय राष्ट्रपतिं ट्रम्पम् अभिनन्दयति। सः ईरान देशस्योपरि कृताक्रमणस्य सचलचित्राङ्कनमपि प्रकाशितवान्। सः इतोपि अवदत् यत् ऑपरेशन राइजिंग लॉयन इत्यस्मिन् इस्रायेल देशः यथार्थतया अद्भुतानि कार्याणि अकरोदिति। History will record that President Trump acted to deny the world's most dangerous regime the world's most dangerous weapons. His leadership today has created a pivot of history that can help lead the Middle East and beyond to a future of prosperity and peace. President Trump and I often say, peace through strength. First comes strength, then comes peace. President Trump and the United States acted with a lot of strength. President Trump, I thank you. The people of Israel thank you. The forces of civilization thank you.
अन्ते क्रीडावार्तायाम् एण्डरसन तेण्डुलकर ट्रॉफी क्रीडायाः प्रथमायां स्पर्धायाम् आतिथेयः इंग्लैण्डदेशः किञ्चित् कालपूर्वं